ओम श्री जगदम्बार्पणमस्तु इति श्रीमूकपञ्चशती कटाक्षशतकम् अत्यन्तशीतलमतन्ध्रयतु क्षणार्धम् अस्तोकविभ्रममनङ्गविलासकन्दम् अल्पस्मिताधृतमपारकृपाप्रवाहम् अक्षिप्ररोगमचिरान्मयि कामकोटि मोहान्धकारनिवहं विनिहन्तु मीढे मूकात्मनामपि महाकवितावधान्यान् श्रीकाञ्चिदेशशिशिरीकृतिजागरूकान् एकाम्रनाथ तरुणी करुणावलोकान् मातर्जयन्ति ममताग्रहमोक्षणानि माहेन्द्रनीलरुचिशिक्षणदक्षिणानि कामाक्षि कल्पितजगत्त्रयरक्षणानि त्वद्वीक्षणानि वरदानविचक्षणानि आनङ्गतन्त्रविधिदर्शितकौशलानाम् आनन्दमन्दपरिघूर्णितमन्तराणां तारल्यमम्ब तव ताडितकर्णसीम्नां कामाक्षि केलतिकटाक्षनिरीक्षणानां कल्लोलितेन करुणारसवेलितेन कल्माषितेन कमनीय मृदुस्मितेन मामञ्चितेन तव किञ्चन कुञ्चितेन कामाक्षितेन शिशिरीकुरु वीक्षितेन साहाय्यकं गतवती मुहुरर्जुनस्य मन्दस्मितस्य परितोषित भीमचेता कामाक्षि पाण्डवचमूरिव तावकीना कर्णान्तिकं चलति हन्त कटाक्षलक्ष्मीः अस्तं क्षणान्नयतु मे परितापसूर्यम् आनन्दचन्द्रमसमानयतां प्रकाशं कालान्धकारसुषमां कलयन् दिगन्ते कामाक्षि कोमलकटाक्षनिशागमस्ते ताटङ्कमौक्तिकरुचाङ्कुरधन्तकान्तिः कारुण्यहस्तिपशिखामणिनादिरूढः उन्मूलयत्व शुभपातपमस्मदीयं कामाक्षि तावककटाक्षमतङ्गजेन्द्रः छायाभरेण जगतां परितापहारी ताटङ्करत्नमणितल्लजपल्लवश्रीः कारुण्यनाम विकिरन्मकरन्दजालम् कामाक्षि राजति कटाक्षसुरद्रुमस्ते सूर्याश्रयप्रणयिनी मणिकुण्डलांशु लौहित्यकोकनधकाननमाननीया यान्ति तव स्मरहराननकान्तिसिन्धुं कामाक्षि राजति कटाक्षकलिन्दकन्याम् प्राप्नोति यं सुकृतिनं तव पक्षपातात् कामाक्षि वीक्षणविलासकलापुरन्द्री सद्यस्तमेव किल मुक्तिवधूर्वृणीते तस्मान्नितान्तमनयोरिदमैकमद्यम् यान्ति सदैव मरुतामनुकूलभावं ब्रूवल्लिशक्रधनुरुल्लसितारसार्द्रा कामाक्षि कौतुकतरङ्गितनीलकण्ठा कादम्बिनीव तव भाति कटाक्षमाला गङ्गाम्बसी स्मितमये तपनात्मजेव गङ्गाधरो रसिनवोत्पलमालिकेव वक्त्रप्रभासरसि शैवलमण्डलीव कामाक्षि राजति कटाक्षरुचिच्छटाते
संस्कारतः किमपि कन्दलितान् रसज्ञ केदारसीम्नि सुधियाम्बुपभोगपाग्यान् कल्याणसूक्तिलहरी कलमाङ्कुरान्नः कामाक्षि पक्ष्मलयतु त्वदपाङ्गमेघः चाञ्चल्यम् एव नियतं कलयन् प्रकृत्या मालिन्यभूश्रुतिपथाक्रमजागरूकः कैवल्यम् एव किमु कल्पयते न तानां कामाक्षि चित्रमपि ते करुणाकटाक्षः सञ्जीवनी जननि चूतशिलीमुखस्य सम्मोहने शशिकिशोरगशेखरस्य संस्तम्भने च ममताग्रगचेष्टितस्य कामाक्षि वीक्षणकला परमौषधं ते नीलोऽपि रागमतिकं जनयन् पुरारेः लोलोऽपि भक्तिमधिकां दृढयन् नराणां वक्रोऽपि देवि नमतां समतां वितन्वन् कामाक्षि नृत्यतु मयि त्वदपाङ्गपातः कामद्रुगो हृदययन्त्रन जागरूका कामाक्षि चञ्चलदृगञ्चलमेकला ते आश्चर्यमम्ब भजतां झटिति स्वकीय सम्पर्क एव विदुनोति समस्तपन्दान् कुण्टीकरोतु विपदं मम कुञ्चितभ्रू चापाञ्चितश्रितविदेह भवानुरागः रक्षोपकारमनिशं जनयन् जगत्यां कामाक्षि राम इव ते करुणाकटाक्षः श्रीकामकोटिशिवलोचनशोषितस्य शृङ्गारबीजविभवस्य पुनः प्ररोगे प्रेमाम्बसार्द्रमचिरात् प्रचुरेण शङ्के केदारमम्ब तव केवलदृष्टिपातम् माहात्म्यशेभधिरसौ तव दुर्विलङ्घ्य संसारविन्ध्यगिरिकुण्टनकेलिचुञ्चुः धैर्याम्बुधिं पशुपतेश्चुलुकीकरोति कामाक्षि वीक्षण विजृम्भन कुम्भजन्मा पीयूषवर्षशिशिरा स्फुटदुत्पलश्री मैत्री निसर्गमधुराकृततारकाप्तिः कामाक्षि संश्रितवती वपुरष्टमूर्तेः ज्योत्स्नायते भगवती त्वदपाङ्गमालाम् अम्बस्मर प्रतिभटस्य वपुर्मनोज्ञम् अम्बोजकाननम् इवाञ्छितकण्टकाभम् भृङ्गीव चुम्बति सदैव सपक्षपाता कामाक्षि कोमलरुचि स्वदपाङ्गमालाम् केशप्रभा पटलनीलवितानजाले कामाक्षि कुण्डलमणि च विदीपशोभे शङ्के कटाक्षरुचिरङ्गतले कृपाख्या शैलूषिका नटति शङ्करवल्लभे ते अत्यन्तशीतलमतन्त्रयतु क्षणार्धम् अस्तोकविभ्रममनङ्गविलासकन्दम् अल्पस्मिताद्रुतमपारकृपाप्रवाहम् अक्षिप्ररोहमचिरान्मयि कामकोटि मन्दाक्षरागतरलीकृतिपारतन्द्र्यात् कामाक्षि मन्तरतरां त्वदपाङ्गडोलाम् आरुह्य मन्दमतिकौतुकशालि चक्षुः आनन्दम् येति मुहुरर्धशशाङ्क मौलेः
त्र्यम्बकं त्रिपुरसुन्दरि हर्म्यभूमिः अङ्गं विहारसरसी करुणाप्रवाहः दासाश्च वासवमुखाः परिपालनीयम् कामाक्षि विश्वमपि वीक्षण बुभृतस्ते वागीश्वरी सहचरी नियमेन लक्ष्मीः ब्रूवल्लरी वशकरी भुवनानि गेहम् रूपं त्रिलोकनयनामृतमम्ब तेषां कामाक्षि येषु तव वीक्षण पारतन्त्री माहेश्वरं झटिति मानसमीनमम्ब कामाक्षि धैर्यजलदौ नितरां निमग्नं जालेन शृङ्खलयति त्वदपाङ्गनाम्ना विस्तारितेन विषमायुधदाशकोऽसौ उन्मत्य बोधकमलाकरमम्ब जाढ्य स्तम्भे रमं मम मनो विपिने भ्रमन्तम् कुण्टीकुरुष्व तरसा कुटिलाग्रसीम्ना कामाक्षि तावक कटाक्ष महाङ्कुशेन उद्वेलितस्तबकितैर्ललितैर्विलासैः उत्थाय देवि तव गाढकटाक्षपुञ्जात् दूरं पलाययतु मोहमृगीकुलं मे कामाक्षि सत्वरमनुग्रहकेसरीन्द्रः स्नेहाधृतां विधलितोत्पलकान्तिचोरां जेतारम् एव जगदीश्वरि जेतु कामः मानोद्धतो मकरकेतुरसौ दुनीते कामाक्षि तावक कटाक्ष कृपानवल्लीं श्रौतिं व्रजन्नपि सदा सरणिं मुनीनां कामाक्षि सन्ततमपि स्मृतिमार्गगामी कौटिल्यमम्ब कथमस्ति रतां च दत्ते चौर्यं च पङ्कजरुचां त्वदपाङ्गपातः नित्यं श्रुतेः परिचितो यतमानम् एव नीलोत्पले निजसमीपनिवासलोलम् प्रीत्यैव पाठयति वीक्षणदेशिकेन्द्रः कामाक्षि किं नु तव कालिमसम्प्रदायम् भ्रान्त्वा मुहुर्स्तबकितस्मितपेन राशौ कामाक्षि वक्त्ररुचिसञ्चय वारिरास्तौ आनन्दति त्रिपुरमर्दननेत्रलक्ष्मीः आलम्भ्य देवि तव मन्दमपाङ्गसेतुं श्यामा तव त्रिपुरसुन्दरि लोचनश्रीः कामाक्षि कन्दलितं ये दुरतारकान्तिः ज्योत्स्नावती स्मितरुचापि कथं तनोति स्पर्धा महो कुवलयैश्च तथा चकोरैः कालाञ्जनं च तव देवि निरीक्षणं च कामाक्षि साम्यसरणीं समुपैति कान्त्या निःशेषनेत्रसुलभं जगतीषु पूर्वम् अन्ये त्रिनेत्रसुलभं दुगिनाद्रिकन्ये धूमाङ्कुरो मकरकेतनपावकस्य कामाक्षि नेत्ररुचिनीलिमचातुरीते अत्यन्तमद्भुतम् इदं नयनत्रयस्य हर्षोदयं जनयते हरिणाङ्कमौलेः आरम्भलेश समये तव वीक्षणस्य कामाक्षि मूकमपि वीक्षणमात्रनम्रम् सर्वज्ञता सकललोकसमक्षम् एव कीर्ति स्वयंवरणमाल्यवती वृणीते कालाम्बुवाग इव ते परितापहारी
कामाक्षि पुष्करमदः कुरुते कटाक्षः पूर्वः परं क्षणरुचा समुपैति मैत्रीम् अन्यस्तु सन्ततरुचिं प्रकटीकरोति सूक्ष्मेऽपि दुर्गमतरेऽपि गुरुप्रसाद साहाय्यकेन विचरन्नपवर्गमार्गे संसारपङ्कनिचयेन पतत्यमुं कामाक्षि गाढमवलम्ब्य कटाक्षयष्टिम् कामाक्षि सन्ततमसो हरिनीलरत्न तम्बे कटाक्षरुचिपुञ्जमये भवत्याः बद्धोऽपि भक्तिनिगलैर्मम चित्तहस्ति स्तम्भं च बन्धमपि मुञ्चति हन्तचित्रम् कामाक्षि कार्ष्ण्यमपि सन्ततम् अञ्जनं च बिभ्रन्निसर्गतरलोऽपि भवत्कटाक्षः वैमल्यमन्वगमनञ्जनतां च भूयः स्थैर्यं च भक्तहृदयाय कथं ददाति मन्दस्मितस्तबकितं मणिकुण्डलांशु स्तोमप्रवालरुचिरं शिशिरीकृताशं कामाक्षि राजति कटाक्षरुचेः कदम्बम् उद्यानमम्बकरुणा हरिणीक्षणायाः कामाक्षि तावक कटाक्ष महेन्द्रनील सिंहासनं श्रितवतो मकरध्वजस्य साम्राज्यमङ्गलविदो मणिकुण्डलश्रीः नीराजनोत्सवतरङ्गितदीपमाला मातः क्षणं स्नपय मां तव वीक्षितेन मन्दाक्षितेन सुजनैरपरोक्षितेन कामाक्षि कर्मतिमिरोत्करभास्करेण श्रेयस्करेण मधुपद्युतितस्करेण प्रेमापघापयसि मज्जनमारचय्य मन्दस्मितां शुकृतभस्मविलेपनेन कामाक्षि कुण्डलमणिद्युतिभिर्जटालः श्रीकण्ठम् एव भजति तव दृष्टिपातः कैवल्यधाय करुणारसकिङ्कराय कामाक्षि गन्धलितविभ्रमशङ्कराय आलोकनाय तव भक्तशिवङ्कराय मातर्नमोऽस्तु परतन्त्रितशङ्कराय साम्राज्यमङ्गलविदो मकरध्वजस्य लोलालकालिकृततोरणमाल्यशोभे कामेश्वरी प्रचलदुत्पलवैजयन्ती चातुर्यं येति तव सञ्चलदृष्टिपातः मार्गेण मञ्जुकचकान्तितमोवृतेन मन्दायमानगमना मदनातुरासौ कामाक्षि दृष्टिरयते तव शङ्कराय सङ्केतभूमिमचिरादभिसारिकेव व्रीडानुवृत्तिरमणीकृतसाहचर्या शैवालितां गलरुचा शशिशेखरस्य कामाक्षि कान्तिसरसिं त्वदपाङ्गलक्ष्मीः मन्दं समाश्रयति मज्जनकेलनाय